ॐ शिव मानस पूजः ॐ रत्ने कल्पितमासनम् हिमजले स्नानम् च दिव्यम्बरम् नानारत्न विभूषितम् मृगमदा मोदाङ्कितम् चन्दनम् जाति चम्पक बिल्व पात्र रचितम् पुष्पम् च धूपम् तथा दीपम् देवदयानिधे पशुपते हृत्कल्पितम् चन्दनम् सौवर्णे नवखण्डरण्खण्ड रचिते पात्रे घृतम् पायसम् भक्ष्यम् पञ्चविधम् पयोदधियुतम् रम्भाफलम् पानकम् शाकानामयुतम् जलम् रुचिकरम् कर्पूरखण्डोजलम् ताम्बूलम् मनसा मया विरचितम् भक्त्या प्रभो स्वीकुरु छात्रम् चामरयोर्युगम् व्यजनकम् चादर्शकम् निर्मलम् वीणा भेरि मृदङ्ग काला हलकला गीतम् च नित्यम् तथा साष्टाङ्गम् प्रणति स्तुतिर्बहुविधा एतत्समस्तम् मया सङ्कल्पेन समर्पितम् तव विभो पूजाम् गृहाणा प्रभु आत्मा त्वम् गिरिजामते सहचरा प्राणः शरीरम् गृहम् पूजाते विषयोपभोगरचना निद्रा समाधिस्थिति सञ्चारपदयो पदाक्षिणविधि स्तोत्राणि सर्वागिरो याद्यात् कर्म करोमि तत्तदखिलम् शम्भो तवाराधनम् करचरणकृतम् वा कायजम् कर्मजम् वा श्रवणनयनजम् वा मानसम् वापराधम् विहितमविहितम् वा सर्वमेतच्छमस्व जय जय करुणाब्दे श्रीमहादेव शम्भो ॐ नमः शिवाय शम्भाय हरये परमात्मने प्रणतग्लिशनाशाय योगिनां पतये नमः ॐ पार्वती पतये हर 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 महादेव शम्भो।